अस्य श्री दक्षिणामूर्ति सहस्रनामस्तोत्रस्य ब्रह्मा ऋषिः, अनुष्टुप् छन्दः, श्री दक्षिणामूर्ति देवता। ॐ बीजं, स्वाहा शक्तिः, नमः कीलकम्, मेधा दक्षिणामूर्ति प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानं सिद्धितो यनिधेर्मध्ये रत्नग्रैवे मनोरमे कदम्बवनिकामध्ये श्रीमद्वटतरोरतः आसीनमाद्यं पुरुष मादिमध्यान्तवर्जितं शुद्धस्फटिकगोक्षीर शरत्पूर्णेन्दुशेखरं दक्षिणे चाक्षमालां च वह्निं वैवामहस्तके जटामण्डलसंलग्न सीतां सुकरमण्डितं नागहारधरं चारु कङ्कणैः कटिसूत्रकैः विराजमानवृषभं व्याघ्रचर्माम्बरावृतं चिन्तामणिमहाबृन्दैः कल्पकैः कामधेनुभिः चतुष्षष्टिकलाविद्या मूर्तिभिः श्रुतिमस्तकैः रत्नसिंहासने साधु द्वीपिचर्म समायुते तत्राष्टदलपद्मस्य कर्णिकायां सुशोभने वीरासने समासीनं लम्बदक्ष पदाम्बुजं ज्ञानमुद्रां पुस्तकं च वराभीतिधरं हरं पादमूलसमाक्रान्त महापस्मारवैभवं रुद्राक्षमालाभरण भूषितं भूतिभासुरं गजचर्मोत्तरीयं च मन्दस्मितमुखाम्बुजं सिद्धबृन्दैर्योगिबृन्दैर्मुनिबृन्दैर्निषेवितम् आराध्यमानवृषभ मग्निं दुरविलोचनं पूरयन्तं कृपादृष्ट्या पुमर्धानाश्रिते जने एवं विभावयेदीसं सर्वविद्याकणानिधिम्। ॐ स्तोत्रम्। देवदेवो महादेवो देवानामपि देशिकः दक्षिणामूर्तिरीशानो दयापूरितरिङ्मुखः कैलासशिखरोत्तुङ्ग कमनीय निजाकृतिः वटद्रुमतटी दिव्य कनकासनसंस्थितः कटीतटपटीभूत करिचर्मोज्ज्वलाकृतिः पाटीरपाण्डुराकार परिपूर्णसुधाधिपः जटाकोटीरघटित सुधाकरसुधाप्लुतः पश्यल्ललाटसुभग सुन्दरभ्रूविलासवान् कटाक्ष सरणीनिर्य करुणापूर्णलोचनः कर्णालोलतटिद्वर्ण कुण्डलोज्ज्वलगण्डभूः तिलप्रसूनसंकासा नासिका पुटभासुरः मन्दस्मितस्फुरन्मुग्ध महनीयमुखाम्बुजः कुन्दकुड्मलसंस्पर्धि दन्तपङ्क्तिविराजितः सिन्दूरारुणसुस्निग्ध कोमलाधरपल्लवः शङ्खाटोपगलद्दिव्य गलवैभवमञ्जुलः करकन्दलितज्ञान। मुद्रारुद्राक्षमालिकः। अन्यहस्ततलन्यस्त वीणापुस्तोल्लसद्वपुः। विशालरुचिरोरस्क बलिमत्पल्लवोदरः। बृहत्कटिनितम्बाढ्यः पीवरोरुद्वयान्वितः। जङ्घाविजिततूणीर तुङ्गगुल्फायुगोज्ज्वलः। मृदुपाटलपादाब्ज श्चन्द्राभनखदीधितिः। अपसव्योरुविन्यस्त सव्यपादसरोरुहः। घोरापस्मारनिक्षिप्त धीरदक्ष पदाम्बुजः। सनकादिमुनिध्येयः सर्वाभरणभूषितः। दिव्यचन्दनलिप्ताङ्गश्चारुहासपरिष्कृतः। कर्पूरधवलाकारः कन्दर्पासतसुन्दरः। कात्यायनी प्रेमनिधिः करुणारसवारिधिः। कामितार्थप्रदः श्रीमत् कमलावल्लभप्रियः। कटाक्षितात्मविज्ञानः कैवल्यानन्दकन्दलः। मन्दहाससमानेन्दु श्चिनाज्ञा नतमस्थितः। संसारानलसन्तप्त जनतामृतसागरः। गम्भीरहृदयाम्भोज नभो मणिनिभाकृतिः। निसाकरकराकार वशीकृतजगत्त्रयः। तापसाराध्यपादाब्ज स्तरुणानन्दविग्रहः। भूतिभूषितसर्वाङ्गो भूताधिपतिरीश्वरः। वदनेन्दुस्मितज्योत्स्ना निलीन त्रिपुराकृतिः। तापत्रयतमो भानुः पापारण्यदवानलः। संसारसागरोद्धर्ता हंसाग्र्योपास्य विग्रहः। ललाटहुतबुग्दग्ध मनोभवसुभाकृतिः। तुच्छीकृतजगज्जाल स्तुषारकरशीतलः। अस्तङ्गतसमस्तेच्छो निस्तुलानन्दमन्धरः। धीरोदात्तगुणाधार उदारवरवैभवः। अपारकरुणामूर्ति रज्ञानध्वान्तभास्करः। भक्तमानसहंसाग्र्यो भवामयभिषक्तमः। योगीन्द्रपूज्यपादाब्जो योगपट्टोल्लसत्कटिः। शुद्धस्फटिकसंकासो बद्धपन्नगभूषणः। नानामुनिसमाकीर्णो नासाग्रण्यस्तलोचनः। वेदमूर्धैकसंवेद्यो नादध्यानपरायणः। धराधरेन्दुरानन्द सन्दोहरससागरः। द्वैतबृन्द विमोहान्ध्य पराकृतदृगद्भुतः। प्रत्यगात्मा परञ्ज्योतिः पुराणः परमेश्वरः। प्रपञ्चोपशमः प्राज्ञः पुण्यकीर्तिः पुरातनः। सर्वाधिष्ठानसन्मात्रः स्वात्मबन्धः हरोहरः। सर्वप्रेमनिजाहासः सर्वानुग्रहकृच्छिवः। सर्वेन्द्रियगुणाभासः सर्वभूतगुणाश्रयः। सच्चिदानन्दपूर्णात्मा सर्वभूतगुणाश्रयः। सर्वभूतान्तरः साक्षी सर्वज्ञः सर्वकामदः। सनकादिमहायोगी समाराधितपादुकः। आदिदेवो दयासिन्धुः शिक्षितासुरविग्रहः। यक्षकिन्नरसंसेव्यो किन्नरगन्धर्व स्तूयमानात्मवैभवः। ब्रह्मादिदेवविनुतो योगमायानियोजकः। शिवयोगी शिवानन्दः शिवभक्तसमुद्धरः। वेदान्तसारसन्दोहः सर्वसत्त्वावलम्बनः। वटमूलाश्रयो वाग्मी मान्यो मलयजप्रियः। सुशीलो वाञ्छितार्थज्ञः प्रसन्नवदनेक्षणः। नृत्तगीतकलाभिज्ञः कर्मवित्कर्ममोचकः। कर्मसाक्षी कर्ममयः कर्मणां च फलप्रदः। ज्ञानदाता सदाचारः सर्वोपद्रवमोचकः। अनाथनाथो भगवानाश्रितामरपादपः। वरप्रदः प्रकाशात्मा सर्वभूतहिते रतः। व्याघ्रचर्मासनासीना आदिकर्ता महेश्वरः। सुविक्रमः सर्वगतो विशिष्टजनवत्सलः। चिन्ताशोकप्रशमनो जगदानन्दकारकः। रश्मिमान् भुवनेशश्च देवासुरसुपूजितः। मृत्युञ्जयो व्योमकेशः षट्त्रिंशत्तत्त्वसङ्ग्रहः। अज्ञातसम्भवो भिक्षुर्द्वितीयो दिगम्बरः। समस्तदेवतामूर्तिः सोमसूर्याग्निलोचनः। सर्वसाम्राज्यनिपुणो धर्ममार्गप्रवर्तकः। विश्वाधिकः पशुपतिः पशुपाशविमोचकः। अष्टमूर्तिर्दीप्तमूर्तिर्नामोच्चारणमुक्तिदः। सहस्रादित्यसङ्काशः सदा षोडशवार्षिकः। दिव्यकेलीसमायुक्तो दिव्यमाल्याम्बरावृतः। अनर्घरत्नसम्पूर्णो मल्लिकाकुसुमप्रियः। तप्तचामीकराकारो जितदावानलाकृतिः। निरञ्जनो निर्विकारो निजावासो निराकृतिः। जगद्गुरुर्जगत्कर्ता जगदीशो जगत्पतिः। कामहन्ता काममूर्तिः कल्याणवृषवाहनः। गङ्गाधरो महादेवो दीनबन्धविमोचकः। धूर्जटिः खण्डपरशुः सद्गुणो गिरिजासकः। अव्ययो भूतसेनेशः पापघ्नुः पुण्यदायकः। उपदेष्टा दृढः प्रज्ञो रुद्रो रोगविनाशनः। नित्यानन्दो निराधारो हरो देवशिखामणिः। प्रणतार्तिहरः सोमः सान्द्रानन्दो महामतिः। आश्चर्यवैभवो देवः संसारार्णवतारकः। यज्ञेशो राजराजेशो भस्मरुद्राक्षलाञ्छनः। अनन्तस्तारकः स्थाणुः सर्वविद्येश्वरो हरिः। विश्वरूपो विरूपाक्षः प्रभुः परिबृढो दृढः। भव्यो जितारिषड्वर्गो महोदारो विशासनः। सुकीर्तिरादिपुरुषो जरामरणवर्जितः। प्रमाणभूतो दुर्ज्ञेयः पुण्यः परपुरञ्जयः। गुणाकरो गुणाश्रेष्ठः सच्चिदानन्दविग्रहः। सुखदः कारणं कर्ता भवबन्धविमोचकः। अनिर्विण्णो गुणग्राही निष्कलङ्कः कलङ्कः। पौरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः चराचरात्मा सूक्ष्मात्मा विश्वकर्मा तमोपहृत् भुजङ्गभूषणो भर्ग स्तरुणः करुणालयः अणिमादिगुणोपेतो लोकवस्य विधायकः योगपट्टधरो मुक्तो मुक्तानां परमागतिः गुरुरूपधरः श्रीमत् परमानन्दसागरः सहस्रबाहुः सर्वेशः सहस्रावयवान्वितः सहस्रमूर्धा सर्वात्मा सहस्राक्षः सहस्रपात् निराभासः सूक्ष्मतनुर्हृदि ज्ञातः परात्परः सर्वात्मगः सर्वसाक्षी निःसङ्गो निरुपद्रवः निष्कलः सकलाध्यक्ष चिन्मयस्तमसः परः ज्ञानवैराग्यसम्पन्नो योगानन्दमयः शिवः शाश्वतैश्वर्यसम्पूर्णो महायोगीश्वरेश्वरः सहस्रशक्तिसंयुक्तः पुण्यकायो दुरासदः तारकब्रह्मसम्पूर्ण तपस्वी जनसंवृतः विधीन्द्रामरसम्पूज्यो ज्योतिषां ज्योतिरुत्तमः निरक्षरो निरालम्बः स्वात्मा रामो विकर्तनः निरवद्यो निरातङ्को भीमो भीमपराक्रमः वीरभद्रः पुरारातिर्जलन्धरो शिरोहरः अन्धकासुरसंहर्ता भगनेत्रभिदद्भुतः विश्वग्रासो धर्मशत्रुर्ब्रह्मज्ञानैकमन्धरः अग्रेसरस्तीर्थभूतः शीतभस्मावकुण्ठनः अकुण्ठमेधाः श्रीकण्ठो वैकुण्ठः परमप्रियः ललाटोज्ज्वलनेत्राब्ज स्तुषारकरशेखरः गजासुरशिरश्छेत्ता गङ्गोद्भासितमूर्धजः कल्याणाचलकोदण्डः कमलापतिसायकः वारांसेवधितूणीरः सरोजासनसारथिः त्रयीतुरङ्गसङ्क्रान्तो वासुकिज्याविराजितः रवीन्दुचरणाचारी धरारथविराजितः त्रयन्तप्रग्रहोदार चारुघण्टारवोज्ज्वलः उत्तानपर्वलोमाढ्यो लीलाविजितमन्मदः जातु प्रपन्नजनता जीवनोपायनोत्सुकः संसारार्णवनिर्मग्न समुद्धरणपण्डितः मदद्विरदधिक्कारी गतिमञ्जुलवैभवः मत्तकोकिलमाधुर्य रसनिर्भरगीर्गणः कैवल्योदधिकल्लोल लीलाताण्डवपण्डितः विष्णुर्जिष्णुर्वासुदेवः प्रभविष्णुः पुरातनः वर्धिष्णुर्वरदो वैद्यो हरिर्नारायणोच्युतः अज्ञानवनदावाग्निः प्रज्ञाप्रासादभूपतिः सर्पभूषितसर्वाङ्गः कर्पूरोज्ज्वलिताकृतिः अनादिमध्यनिधनो गिरीशो गिरिजापतिः वीतरागो विनीतात्मा तपस्वी भूतभावनः देवासुरगुरुर्ध्येयो देवासुरनमस्कृतः देवादिदेवो। देवर्षि देवासुरवरप्रदः। सर्वदेवमयोऽचिन्त्यो देवात्मा चात्मसम्भवः। निर्लेपो निष्प्रपञ्चात्मा निर्विघ्नो विघ्ननाशकः। एकज्योतिर्निरातङ्को व्याप्तमूर्तिरनाकुलः। निरवद्यपदोपाधि विद्याराशिरनुत्तमः। नित्यानन्दः सुराध्यक्षो निःसङ्कल्पो निरञ्जनः। निष्कलङ्को निराकारो निष्प्रपञ्चो निरामयः। विद्याधरो वियत्केशो मार्कण्डेयवरप्रदः। भैरवो भैरवीनाथः कामदः कामलासनः। वेदवेद्यः सुरानन्दो लसज्ज्योतिः प्रभाकरः। चूडामणिः सुराधीशो यज्ञगेयो हरिप्रियः। निर्लेपो नीतिमान् सूत्री श्रीहालाहलसुन्दरः। धर्मदक्षो महाराजः किरीटी वन्दितो गुहः। माधवो यामिनीनादः शम्बरः सबरीप्रियः। सङ्गीतवेत्ता लोकज्ञः शान्तः कलशसम्भवः। ब्रह्मण्यो वरदो नित्यः शूली गुरुवरो हरः। मार्ताण्डः पुण्डरीकाक्षो लोकनायकविक्रमः। मुकुन्दार्च्यो वैद्यनाथः पुरन्दरवरप्रदः। भाषाविहीनो भाषाज्ञो विघ्नेशो विघ्ननाशनः। किन्नरेशो बृहद्भानुः श्रीनिवासः कपालभृत्। विजयो भूतभावज्ञो भीमसेनो दिवाकरः। बिल्वप्रियो वसिष्ठेशः सर्वमार्गप्रवर्तकः। ओषधीशो वामदेवो गोविन्दो नीललोहितः। षडर्धनयनः श्रीमन् महादेवो वृषध्वजः। कर्पूरदीपिकालोलः कर्पूररसचर्चितः। अव्याज करुणामूर्ति त्यागराजः क्षपाकरः। आश्चर्य विग्रहः सूक्ष्मः सिद्धेशः स्वर्णभैरवः। देवराजः कृपासिन्धु रद्वयो मितविक्रमः। निर्भेदो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान्। निरपायो निरासङ्गो निःशब्दो निरुपाधिकः। भवः सर्वेश्वरः स्वामी भवभीति विभञ्जनः। दारिद्र्य तृणकूटाग्नि दारितासुरसन्ततिः। मुक्तिदो मुदितो कुब्जो धार्मिको भक्तवत्सलः। अभ्यासातिशयज्ञेय चन्द्रमौलिः कलाधरः। महाबलो महावीर्यो विभुः श्रीसः शुभप्रदः। सिद्धः पुराणपुरुषो रणमण्डलभैरवः। सद्यो जातो वटारण्य वासी पुरुषवल्लभः। हरिकेशो महात्राता नीलग्रीवः सुमङ्गलः। हिरण्यबाहुस्तीक्ष्णांशुः कामेशः सोमविग्रहः। सर्वात्मा सर्वकर्ता च ताण्डवो मुण्डमालिकः। अग्रगण्यः सुगम्भीरो देशिको वैदिकोत्तमः। प्रसन्नदेवो वागीश चिन्तितातिमिरभास्करः। गौरीपतिस्तुङ्गमौळि मखराजो महाकविः। श्रीधरः सर्वसिद्धेशो विश्वनाथो दयानिधिः। बहिर्दृष्टिः सिद्धवेष मनोहरः कृत्तिवासाः कृपासिन्धुर्मन्त्रसिद्धो मतिप्रदः महोत्कृष्टः पुण्यकरो जगत्साक्षी सदाशिवः महाक्रतुर्महायज्वा विश्वकर्मा तपोनिधिः छन्दोमयो महाज्ञानी सर्वज्ञो देववन्दितः सार्वभौमः सदानन्दः करुणामृतवारिधिः कालकालः कलिध्वंसी जरामरणनाशकः सितिकण्ठश्चिदानन्दो योगिनी गणसेवितः चण्डीसः सुखसंवेद्यः पुण्यश्लोको दिवस्पतिः स्थायी सकलतत्त्वात्मा सदा सेवकवर्धनः रोहितास्वः क्षमारूपी तप्तचामीकरप्रभः त्र्यम्बको वररुचिर्दे वदेवश्चतुर्भुजः विश्वम्भरो विचित्राङ्गो विधाता पुरशासनः सुब्रह्मण्यो जगत्स्वामी रोहिताक्षः शिवोत्तमः नक्षत्रमालाभरणो मघवान् अघनाशनः विधिकर्ता विधानज्ञः प्रधान पुरुषेश्वरः चिन्तामणिः सुरगुरुर्ध्येयो नीराजनप्रियः गोविन्दो राजराजेशो बहुपुष्पार्चनप्रियः सर्वानन्दो दयारूपी शैलजा सुमनोहरः सुविक्रमः सर्वगतो हेतुसाधनवर्जितः वृषाङ्को रमणीयाङ्गः सदङ्घ्रिः सामपारगः मन्त्रात्मा कोटिकन्दर्पा सौन्दर्य रसवारिधिः यज्ञेशो यज्ञपुरुषः सृष्टिस्थित्यन्तकारणं परहंसैकजिज्ञास्यः स्वप्रकाशस्वरूपवान् मुनिमृग्यो देवमृग्यो मृगहस्तो मृगेश्वरः मृगेन्द्रचर्मवसनो नरसिंहनिपातनः मुनिवन्द्यो मुनिश्रेष्ठो मुनिवृन्दनिषेवितः दुष्टमृत्युरदुष्टेहो मृत्युहा मृत्युपूजितः अव्यक्तोऽम्बुजजन्मादि कोटिकोटिसुपूजितः लिङ्गमूर्तिरलिङ्गात्मा लिङ्गात्मा लिङ्गविग्रहः यजुर्मूर्तिः साममूर्तिर्रुजूर्तिर्मूर्तिवर्जितः विश्वेशो गजचर्मैका चेलाञ्चितकटीतटः पावनान्तेव सद्योगी जनसार्ध सुधाकरः अनन्तसोमसूर्याग्नि मण्डल प्रतिमप्रभः चिन्ताशोकप्रशमनः सर्वविद्याविशारदः भक्तविज्ञप्तिसन्धाता कर्ता गिरिवराकृतिः ज्ञानप्रदो मनोवासः क्षेम्यो मोहविनाशनः सुरोत्तमश्चित्रभानुः सदा वैभवतत्परः सुहृदग्रेसरः सिद्ध ज्ञानमुद्रो गणाधिपः आगमश्चर्मवसनो वाञ्छितार्थफलप्रदः अन्तर्हितो समानश्च देवसिंहासनाधिपः विवादहन्ता सर्वात्मा कालः कालविवर्जितः विश्वातीतो विश्वकर्ता विश्वेशो विश्वकारणं योगिध्येयो योगनिष्ठो योगात्मा योगवित्तमः। भगवान् बिन्दुनादमयः शिवः। चतुर्मुखादिसंस्तुत्य चतुर्वर्गफलप्रदः। सह्याचलगुहावासी साक्षान्मोक्षरसामृतः। दक्षाध्वरसमुच्छेत्ता पक्षपातविवर्जितः। ओङ्कारवाचकः शम्भुः शङ्करः शशिशीतलः। पङ्कजासनसंसेव्यः किङ्करामरवत्सलः। नतदौर्भाग्यतूलाग्निः कृतकौतुकमङ्गलः। त्रिलोकमोहनः श्रीमत् त्रिपुण्ड्राङ्कितमस्तकः। क्रौञ्चारि जनकः श्रीमत् गणनाथ सुतान्वितः। अद्भुतानन्तवरदो परिच्छिन्नात्मवैभवः। इष्टापूर्तप्रियः सर्व एकवीरः प्रियं वदः। ऊहापोहविनिर्मुक्ता ओङ्कारेश्वरपूजितः। रुद्राक्षवक्षा रुद्राक्षरूपो रुद्राक्षपक्षकः। भुजङ्गेन्द्रलसत्कण्ठो भुजङ्गाभरणप्रियः। कल्याणरूपः कल्याणः कल्याणगुणसंश्रयः। सुन्दरभ्रूः सुनयनः सुललाटः सुकन्धरः। विद्वज्जनाश्रयो विद्वज्जनस्तव्यः पराक्रमः। विनीतवत्सलो नीति स्वरूपो नीतिसंश्रयः। अतिरागी वीतरागी रागहेतुर्विरागवित्। रागहारागसमनो रागदो रागिरागवित्। मनोन्मनो मनोरूपो बलप्रमथनो बलः। विद्याकरो महाविद्यो विद्या विद्याविशारदः। वसन्तकृद्वसन्तात्मा वसन्तेशो वसन्तदः। प्रावृट्कृत्प्रावृडाकारः प्रावृट्कालप्रवर्तकः। शरन्नाथो शरत्काल नासकः शरदाश्रयः। कुन्दमन्दारपुष्पौघ लसद्वायुनिषेवितः। दिव्यदेहप्रभाकूट सन्दीपितदिगन्तरः। देवासुरगुरुस्तव्यो देवासुरनमस्कृतः। वामाङ्गभागविलस श्यामलावीक्षणप्रियः। कीर्त्याधारः कीर्तिकरः कीर्तिहेतुरहेतुकः। शरणागतदीनार्त परित्राणापरायणः। महाप्रेतासनासीनो जितसर्वपितामहः। मुक्तादामपरीताङ्गो नानागानविशारदः। विष्णुब्रह्मादिवन्द्याङ्घ्रि नानादेशैकनायकः। धीरो दात्तो महाधीरो धैर्यदो धैर्यवर्धकः। विज्ञानमय आनन्दमयः प्राणमयोन्नदः। भवाब्धितरणोपायः कविर्दुःस्वप्ननाशनः। गौरीविलाससदनः पिशचानुचरावृतः। दक्षिणाप्रेमसन्तुष्टो दारिद्र्यवडवानलः। अद्भुतनन्तसङ्ग्रामो दक्षावादनतत्परः। प्राच्यात्मा दक्षिणाकारः प्रतीच्यात्मोत्तराकृतिः। ऊर्ध्वाद्यन्यदिगाकारो मर्मज्ञः सर्वशिक्षकः। युगावहो युगाधीशो युगात्मा युगनायकः। जङ्गमस्थावराकारः कैलासशिखरप्रियः। हस्तराजत्पुण्डरीकः पुण्डरीकनिभेक्षणः। लीलाविडम्बितवपुर्भक्तमानसमण्डितः बृन्दारकप्रियतमो बृन्दारकवरार्चितः। नानाविधानेकरत्न लसत्कुण्डलमण्डितः निःसीममहिमा नित्या लीलाविग्रहरूपधृत्। चन्दनद्रवदिग्धाङ्गश्चाम्पेय कुसुमार्चितः समस्तभक्तसुखदः परमाणुर्महाप्रदः। अलौकिको दुष्प्रदर्शः कपिलः कालकन्धरः। कर्पूरगौरः कुशलः सत्यसन्धो जितेन्द्रियः शाश्वतैश्वर्यविभवः पोषकः सुसमाहितः। महर्षिनाधितो ब्रह्मा योनिः सर्वोत्तमोत्तमः। भूमिभारार्तिसंहर्ता षडूर्मि रहितो मृडः। त्रिविष्टपेश्वरः सर्व हृदयाम्बुजमध्यगः। सहस्रदलपद्मस्थः सर्ववर्णोपशोभितः। पुण्यमूर्तिः पुण्यलभ्यः पुण्यश्रवणकीर्तनः। सूर्यमण्डलमध्यस्थश्चन्द्रमण्डलमध्यगः। सद्भक्तध्याननिगलः शरणागतपालकः। श्वेतातपत्ररुचिरः श्वेतचामरवीजितः। सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः। सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणः। आमोदो मोदजनकः सर्पराजोत्तरीयकः। कपाली कोविदः सिद्ध कान्तिसंवलिताननः। सर्वसत्कुरु संसेव्यो दिव्यचन्दनचर्चितः। विलासिनीकृतोल्लास इच्छाशक्तिनिषेवितः। अनन्तानन्दसुखदो नन्दनः श्रीनिकेतनः। अमृताब्धिकृतावासो नित्यक्लीबो निरामयः। अनपायोऽनन्तदृष्टि रप्रमेयो जरोमरः। तमो मोह प्रतिहति रप्रतर्क्यो मृतोऽक्षरः। अमोघबुद्धिराधारा आधाराधेयवर्जितः। ईषणात्रयनिर्मुक्ता इहामुत्र विवर्जितः। ऋग्यजुःसामनयनो बुद्धिसिद्धिसमृद्धिदः। औदार्यनिधिरापूर्णा ऐहिकामुष्मिकप्रदः। शुद्धसन्मात्रसंविद्धि स्वरूप सुखविग्रहः। दर्शनप्रथमाभासो दृष्टिदृश्यविवर्जितः। अग्रगण्योचिन्त्यरूपः कलिकल्मषनाशनः। विमर्शरूपो विमलो नित्यरूपो निराश्रयः। नित्यशुद्धो नित्यबुद्धो नित्यमुक्तो पराकृतः। मैत्र्यादिवासनालभ्यो महाप्रलयसंस्थितः। महाकैलासनिलयः प्रज्ञानघनविग्रहः। श्रीमान् व्याघ्रपुरावासो भुक्तिमुक्तिप्रदायकः। जगद्योनिर्जगत्साक्षी जगदीशो जगन्मयः। जपो जपपरो जप्यो विद्यासिंहासनप्रभुः। तत्त्वानां प्रकृतिस्तत्त्वं तत्त्वं पदनिरूपितः। दिक्कालाद्यनवच्छिन्नः सहजानन्दसागरः। प्रकृतिः प्राकृतातीतो विज्ञानैकरसाकृतिः। निःसङ्कमति दूरस्थ चैत्यचेतनचिन्तनः। तारकानां हृदं तस्थ स्तारकस्तारकान्तकः। ध्यानैकप्रकटो ध्येयो ध्यानी ध्यानविभूषणः। परं व्योम परं धाम परमात्मा परं पदम्। पूर्णानन्दः सदानन्दो नादमध्य प्रतिष्ठितः। प्रमाविपर्ययातीतः प्रणताज्ञाननाशकः। बाणार्चिताङ्घ्रिर्बहुदो बालकेळि कुतूहली। ब्रह्मरूपी ब्रह्मपदं ब्रह्मविद्ब्राह्मणप्रियः। भूक्षेपदत्तलक्ष्मीको भ्रूमध्य ध्यानलक्षितः। यशस्करो रत्नगर्भो महाराजः सुखप्रदः। शब्दब्रह्मा समप्राप्यो लाभकृल्लोकविश्रुतः। शास्ता शिवाद्रिनिलयः शरण्यो याजकप्रियः। संसारवैद्यः सर्वज्ञः सभेषजविभेषजः। मनोवचोभिरग्राह्यः पञ्चकोशविलक्षणः। अवस्थात्रयनिर्मुक्ता स्ववस्था साक्षितुर्यकः। पञ्चभूतादिदूरस्थः प्रत्यगेकरसो व्ययः। षट्चक्रान्तर्गतोल्लासी षड्विकारविवर्जितः। विज्ञानघनसम्पूर्णो वीणावादनतत्परः। नीहाराकारगौराङ्गो महालावण्यवारिधिः। पराभिचारसमनः षडध्वो परिसंस्थितः। सुषुम्नामार्गसञ्चारी बिसतन्तुनिभाकृतिः। पिनाकीलिङ्गरूपश्रीः मङ्गलावयवोज्ज्वलः। क्षेत्राधिपः सुसंवेद्यः श्रीप्रदो विभवप्रदः। सर्ववस्य करः सर्वा दोषः पुत्रपौत्रदः। तैलदीपप्रियशिला पक्वान्ना प्रीतिमानसः। तैलाभिषेकसन्तुष्ट स्थिलभक्षणतत्परः। आपादकणिकामुक्ता भूषा सतमनोहरः। साणोल्लिढमणिश्रेणी रम्यां घृणखमण्डलः। मणिमञ्जीरकिरण किञ्जल्कितपदाम्बुजः। अपस्मारोपरिन्यस्त सव्यपादः सरोरुहः। कन्दर्पतूणाभजङ्घो गुल्फो दञ्चितनूपुरः। करिहस्तोपमेयोरु रादर्शोज्ज्वलजानुभृत्। विसङ्कटकटिन्यस्त वाचालमणिमेखलः। आवर्तनाभिरोमाली वलिमत्पल्लवोदरः। मुक्ताहारलसतुङ्गा विपलोरस्करञ्जितः। वीरासनसमासीनो वीणापुस्तोल्लसत्करः। अक्षमालालसत्पाणि चिन्मुद्रितकराम्बुजः। माणिक्यकङ्कणोल्लासी कराम्बुजविराजितः। अनर्घरत्नग्रैवेय विलसत्कम्बुकन्धरः। अनाकलितसादृश्य चिबुकश्रीविराजितः। मुग्धस्मितपरीपाक प्रकाशितरदाङ्कुरः। चारुचाम्पेयपुष्पाभा नासिकापुटरञ्जितः वरवज्रशिलादर्शा परिभाविकपोलभूः। कर्णद्वयोल्लसद्दिव्या मणिकुण्डलमण्डितः करुणालहरी पूर्णा कर्णान्तायतलोचनः अर्धचन्द्राभनिटिला पाटीरतिलकोज्ज्वलः चारुचामीकराकार जटाचर्चितचन्दनः कैलासशिखरस्पर्धी कमनीयनिजाकृतिः। इति श्रीदक्षिणामूर्तिसहस्रनाम।